अथ नवमोऽध्यायः। ब्रह्मोवाच ज्ञातोऽसि मेद्य सुचिरान्ननुदेयबाझां न ज्ञायते भगवतो गतिरित्यवद्यं नान्यत्वदस्ति भगवन्नपि तन्न शुद्धं मायागुणव्यतिकराद्य दुर्विभासि रूपं यदेतदवबोधरसौदयेन शश्वन्निवृत्ततमसः सदनुग्रहाय आदौ गृहीतमवतारशतैकबीजं यन्नाभिपद्मभवनादहमाविरासं नातः परं परमयद्भवतः स्वरूपम् आनन्दमात्रमविकल्पमविद्धवर्चः पश्यामि विश्वसृजमेकमविश्वमात्मन् भूतेन्द्रियात्मकमदस्त उपाश्रितोऽस्मि तद्वा इदं भुवनमङ्गलमङ्गलाय ध्याने स्मनो दर्शितं त उपासकानां तस्मै नमो भगवते नु विधेम तुभ्यं यो नादृतो नरकभाग्भिरसत्प्रसङ्गैः ये तु त्वदीयचरणाम्बुजकोशगन्धम् जिघ्रन्ति कर्णविवरैः श्रुतिवातनीतं भक्त्या गृहीतचरणः परया च तेषां नापयशि नाथ हृदयाम्बुरुहात् स्वपुंसां तावद्भयं द्रविणगेहसुरनिमित्तं शोकस्पृहा परिभवो विपुलश्च लोभः तावन्ममेत्य आर्तिमूलं यावन्न तेऽङ्घ्रिमभयं प्रवृणीतलोकः दैवेन ते हतधियो भवतः प्रसङ्गात् सर्वाशुभोपशमनाधिमुखेन्द्रियाये कुर्वन्ति कामसुखलेशलवायदीना लोभाभिभूतमनसो कुशलानि शश्वत् क्षुत्रिटृधातुभिरिमा मुहुरर्ध्यमानाः शीतोष्णवातवर्षैरीतरेतराच्च कामाग्निनाच्युतरुषा च सुदुर्भरेण सम्पश्यतो मन उरुक्रमसीदते मे यावत् पृथक्त्वमिदमात्मन इन्द्रियार्थ मायाबलं भगवतो जन ईश पश्येत् तावन्न संसृतिरसौ प्रतिसङ्क्रमेत व्यर्थापि दुःखनिवहं वहति क्रियार्था अह्नया प्रतार्थकरणानिशनिः शयाना नानामनोरथधिया क्षणभग्ननिद्राः दैवा हतार्थरचना ऋषयोऽपि देव युष्मत्प्रसङ्गविमुखा इह संसरन्ति पम्भावयोगपरिभावितहृत्सरोज आस्ये श्रुते क्षितपथो ननु नाथ पुंसां यद्यद्धियात उरुगाय विभावयन्ति तत्तद्वपुः प्रणयसे सदनुग्रहाय नातिप्रसीदति तथोपचितोपचारैर् आराधितः सुरगणैर्हृदिर्बद्धकामैः यत्सर्वभूतदयया सदलभ्यैको नानाजनेष्वपहितः सुहृदन्तरात्मा पुंसामतो विविधकर्मभिरध्वराद्यैर्दानेन चोग्रतपसा व्रतचर्यया च आराधनं भगवतस्तव सत्क्रियार्थो धर्मोऽर्पितः करिचित् ह्रियतेन यत्र शश्वत्स्वरूपमहसैव निपीतभेद मोहाय बोधधिषणाय नमः परस्मै विश्वोद्भवस्थितिलयेषु निमित्तलीला रासाय ते नम इदं चक्रिमेश्वराय यस्यावतारगुणकर्मविडम्बनानि नामानि येषु विगमे विवशा गृह्णन्ति तेनैकजन्मशमलं सहसैव हित्वा संयान्त्यपावृतमृतं तमजं प्रपद्ये यो वा अहं च गिरिशश्च विभुः स्वयं च स्थित्युद्भवप्रलयहेतव आत्ममूलं भित्त्वा त्रिपाद्ववृध एक उरुप्ररोहस्तस्मै नमो भगवते भुवनद्रुमाय लोको विकर्मनिरतः कुशले प्रमत्तः कर्मण्ययं त्वदुदिते भवदर्चने स्वे यस्तावदस्य बलवानिह जीविताशां सद्यश्चिनत्यनिमिषाय नमोऽस्तु तस्मै यस्माद्बिभिम्यहमपि द्विपरार्धधिष्ण्यम् अध्यासितः सकललोकनमस्कृतं यत् तेपे तपो बहुसवो वरुरुत्समानस्तस्मै नमो भगवते धिमखाय तुभ्यं तिर्यङ् मनुष्यविबुधादिषु जीवयोनिष्वात्मेच्छयात्मकृतसेतु परीप्सया यः रेमे निरस्तरतिरप्यवरुद्धदेहस्तस्मै नमो भगवते पुरुषोत्तमाय यो विद्ययानुपहतोऽपि दशार्धवृत्त्या निद्रामुवाह जठरीकृतलोकयात्रः अन्तर्जलैः कशिपुस्पर्शानुकूलां भीमोर्मिमालिनि जनस्य सुखं विवृण्वन् यन्नाभिपद्मभवनादहमासमीड्य लोकत्रयोपकरणो यदनुग्रहेण तस्मै नमस्त उदरस्थभवाय योग निद्रावसानविकसन्नलिनेक्षणाय सोऽयं समस्तजगतां सुहृदेक आत्मा सत्त्वेन यन्मृडयते भगवान् भगेन तेनैव मे दृशमनुस्पृशताद्यथाहं श्रक्ष्यामि पूर्ववदितं प्रणतप्रियोऽसौ एष प्रपन्नवरदो रमयात्मशक्त्या यद्यत्करिष्यति गृहीतगुणावतारः तस्मिन् स्वविक्रममिदं सृजतोऽपि चेतो युञ्जीत कर्मशमलं च यथा विजह्यां नाभिहृधाद्यः सतोऽम्भसि यस्य पुंसो विज्ञानशक्तिरहमासमनन्तशक्तेः रूपं विचित्रमिदमस्य विवृण्वतो मे मारीरशिष्टनिगमस्य गिरां विसर्गः सोऽसावदभ्यकरुणो भगवान् विवृद्ध प्रेमस्मितेन नयनाम्बुरुहं विजृम्भन् उत्थाय विश्वविजयाय च नो विषादं माध्व्या गिरापनयतात् पुरुषः पुराणः। मैत्रेय उवाच
स्वसंभवं निशाम्यैवं तपो विद्यासमाधिभिः यावन्मनोवचः स्तुत्वा विरराम सखिन्नवत् तथाभिप्रेतमन्वीक्ष्य ब्रह्मणो मधुसूदनः विषण्णचेतसं तेन कल्पव्यतिकराम्भसा लोकसंस्थानविज्ञान आत्मनः परिखिद्यतः तमाहागाधया वाचा कश्मलं शमयन्निव। श्रीभगवानुवाच मा वेदगर्भगास्तन्द्रीं सर्ग उद्यममावह तन्मयापादितं ह्यग्रे यन्मां प्रार्थयते भवान् भूयस्त्वं तप आतिष्ठ विद्यां चैव मदाश्रयां ताभ्यामन्तर्निधि ब्रह्मन् लोकान् द्रक्ष्यस्य पावृतान् तथा आत्मनि लोके च भक्तियुक्तः समाहितः द्रष्टासि मां ततं ब्रह्मन् मयि लोकास्त्वमात्मनः यदा तु सर्वभूतेषु दारुष्वग्निमिव स्थितं प्रतिचक्षित मां लोको जह्यात्तर्येव कश्मलं यदा रहितमात्मानं भूतेन्द्रियगुणाशयैः स्वरूपेण मयोपेतं पश्यन् स्वाराज्यमृच्छति नानाकर्मवितानेन प्रजाभव्येऽसि सृक्षतः नात्मावसीदत्यस्मिस्ते वरश्रियान्मदनुग्रह ऋषिमाद्यं न बध्नाति पापीयास्त्वां रजोगुणः यन्मयोमय निर्बद्धं प्रजाः संसृजतोऽपि ते ज्ञातोऽहं भवता त्वद्य दुर्विज्ञेयोऽपि देहिनां यन्मां त्वं मन्यसे युक्तं भूतेन्द्रियगुणात्मभिः तुभ्यं मद्विचिकित्साया मात्मा मे दर्शितो बहिः नालेन सलिले मूलं पुष्करस्य विचिन्वतः यच्च कथारङ्गमत्स्तोत्रं मत्कथाभ्युदयाङ्कितं यद्वा तपसि ते निष्ठा स एष मदनुग्रहः प्रीतोऽहमस्तु भद्रं ते लोकानां विजयेच्छया यदस्तौ शीर्गुणमयं निर्गुणं मानुवर्णयन् य एतेनपमान्नित्यं स्तुत्वा स्तोत्रेण मां भजेत् तस्यासु सम्प्रसीदेयं सर्वकामवरेश्वरः पूर्तेन तपसा यज्ञैर्दानैर्योगसमाधिना राद्धं निःश्रेयसं पुंसां मत्प्रीतिस्तत्त्वविन्मतम् अहमात्मात्मनां धातः प्रेष्ठः सन् प्रेयसामपि अतो मयि रतिं कुर्यात् देहादिर्यत्कृते प्रियः सर्ववेदमयेनेदम् आत्मनात्मात्मयोनिना प्रजाः सृजयथा पूर्वं याश्च मय्यनुशेरते। मैत्रेय उवाच तस्मा एवं जगत्सृष्टे प्रधानपुरुषेश्वरः व्यजेद्यं स्वेन रूपेण कञ्जनाभस्तिरोदधे इति श्रीमद्भागवते महापुराणे पारमहंस्यां सहितायां तृतीयस्कन्धे 9मोऽध्यायः। श्रीकृष्णार्पणमस्तु।